श्रीमन्नारायणीयं दशकं 42 कदाभिजन्मर्क्षदिनेदव प्रभो निमन्त्रितज्ञादिवधूमहीसुरा महानसस्त्वां सविते निधाय सा महानसादौ ववृते व्रजेश्वरी तदो भवत्राणनियोक्तबालक प्रभीतिसङ्क्रत्तनसङ्गुलारवैः विमिश्रमश्राविभवत्समीपतः परिस्फुटत्तारुचडच्चडारवः ततस्तथा कर्णनसम्भ्रमश्रम प्रकम्पिवक्षोजपराव्रजाङ्गनाः भवन्तमन्तर्ददृशु समन्दतो विनिष्पदत्तारुणतारुमध्यकम् किशोरहो किमबूदिदिधृतं प्रदाव्यनन्दः पशुभाच भूसुराः भवन्तमालोक्य यशोदयादृतं शमाश्वशन्नश्रुजालान्त्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयो विशङ्कडं यच्छकटं विपाडितं न कारणं किञ्चिदिहेदिते स्थिताः स्वनासिकादत्तकरास्त्वधीक्षकाः कुमारकस्यास्य भयोतरार्दिनः प्ररोतने लोलपदाम्बुजाहतं मया दृष्टमनोविपर्यकात् इदीचते पालका जगुः पिया तथा किञ्चित् जानतामिदं कुमारकाणामधिदुर्गडं वचः भवत्प्रभावावितुरैरितीरितं मनागिवाच्यङ्गददृष्टभूतनैः प्रवालदाम्रां किमितं पदक्षतं सरोचरं यौनुकुरौ विराजितौ इति प्रसर्वकरुणातरङ्गिताः त्वदङ्गमाभस्प्रशुराङ्गना जनाः अये सुदं देहि जगत्पते कृपा तरङ्गपादात् परिपादमध्यमे इति स्म सङ्गृह्य पिता त्वदङ्गहं मुहुर्मुहुश्लिष्यति जातकण्ठकः अनोलिलीन किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोभिनो दृष्टममुष्य तत्कदं शशुक्तसत्त्वे त्वयि नीलवान् ध्रुवम्। नारायणाखिल गुरो भगवन् नमस्ते श्रीहरे नमः।